नमो नमः। त्रिसप्ततितमप्रसङ्गस्य सुस्वागतम्। अद्य यथा सीमामहोदयेन उक्तं, होलीपर्वणस्य विशेष थीम् इत्युक्ते किं महोदय? पुनः उद्देश्य। प्रबन्धाः अथवा उद्देश्य अथवा हा विषयवस्तु हा उद्देश्य विषयवस्तु विषयवस्तु अस्ति। अतः किञ्चित् पुटानि अपि तथैव रचितवान्। अद्य कार्यसूच्यां किं किम् अस्ति पश्यामः। चित्रस्य वर्णनं कुरु, तदनन्तरं काव्यमहोदय किञ्चित् होलिकायाः दहनम् अथवा पर्वणस्य उपरि वदिष्यति। तदनन्तरं शब्दस्य उपयोगं कुरु। कथामालिनी, अत्र अहम् अद्य अग्रे किं भविष्यति क्रीडा कथामालिनी, किञ्चित् नियमाः सज्जीकर्तुम् इच्छामि। व्यत्यासः किम् इति अहं वदामि अग्रे। अन्तिमे यदि समयः अस्ति चेत् चन्दामामा कथा अथवा रूपक। अस्तु, चित्रस्य वर्णनं कुरु। अग्रिमपुटे एकं चित्रं चिनोतु, तस्य उपरि त्रीणि वाक्यानि रचयतु। अहं पश्यामि गोप्यः। अस्तु। अस्मिन् पुटे चित्रे भवान् वक्तुम् इच्छति वा? चित्रस्य उपरि उपरि अस्य चित्रस्य उपरि दक्षिणतः चित्र गोप्याः यमुनतीरे सा कृष्णेन नृत्यन्ति। ओके। गोपिकाः यमुनातीरे कृष्णेन सह नृत्यन्ति। So saha comes after krishnena. यदि सह उपयोगं करोमि चेत् तृतीय विभक्ति आवश्यकम् अस्ति, अतः कृष्णेन सह। तस्य रात्रं पूर्णचन्द्रम् आसीत्। ओके। पूर्णिमा आसीत् वा? पूर्णिमा आसीत्, तस्मिन् दिने पूर्णिमा आसीत्। पूर्णिमा आसीत्। कृष्णः नृत्यति सर्वे गोप्यः, परन्तु प्रतिगोप्यः अचिन्तयत् कृष्ण नृत्यति केवलं मम। अस्तु। जेलसी, मात्सर्यं। गोपिकाः मात्सर्यम् अनुभवन्ति। एवं विचिन्त्य श्रीकृष्णः केवलं पुनः महोदय राधा वा? No, they thought only with me. ओके। स्वार्थ्यं वा? न, श्रीमद्भागवते पुराण गोप्या गीता अस्ति। गीता नाम गोपिका अस्ति वा?
Gopi Gita. Nama. Nama. गीता नाम गोपी आसीत् वा? No, it's called Gopi Gita. ओ अस्तु, तस्याः नाम गोपी गीता अस्ति वा? Gopi Aham Pashami. रासलीला न वा? रासलीला. परन्तु अत्र रासलीला नास्ति इति अहं चिन्तयामि. अत्र ते होली पर्वणः सन्तोषेण क्रीडन्ति. अहम् अवगच्छामि, परन्तु अहं रासलीलस्य उपरि वक्तुम् इच्छति. अस्तु अस्तु, प्रयासं करोतु महोदय पुनः. Okay, so that's my 4 sentences. न पुनः ऐ थिङ्क् समीचीनं नासीत्, अतः अर्थात् प्रायशः अहं सम्यक् न अवगतवान्. पुनः एकवारं वाक्यं वदतु. भागवत पुराणे गोप्यस्य गीता अस्ति, च अहं गोपी गीता पश्यामि तस्य चित्रे. अहम् अस्मिन् चित्रे गोपीगीतायाः वर्णनम् अस्ति इति स्वीकरोमि अथवा चिन्तयामि. ऐ थिङ्क् दिस् पिक्चर् रेप्रेजेण्ट्स् गोपीगीता. अस्तु, अग्रे अन्य कोऽपि? अहं चतुर्थः चित्रस्य उपरि वदामि. अहं संख्या एव न दत्तवान्. कथक्कली अस्ति. कथक्कली, अस्तु. अस्मिन् चित्रे कथक्कली नृत्यरूपं दर्शितमस्ति. अस्मिन् एतत् नृत्यं केरला राज्येषु प्रसिद्धनृत्यमस्ति. यथा अस्माकं कर्णाटकमध्ये यक्षगान प्रसिद्धमस्ति, तमिळ्नाडुमध्ये भरतनाट्यं प्रसिद्धमस्ति, तथा एव केरळप्रदेशे, केरळराज्ये कथक्कली नृत्यं बहु प्रख्यातं प्रसिद्धमस्ति. अस्मिन् चित्रे सः नर्तकः नीलवर्णस्य बहु अद्भुत वस्त्रं धारितवान् अस्ति. किरीटम् अपि धारितवान् अस्ति. तावदेव. अस्तु, मुकुट अथवा किरीटं. सम्यक्. अहं वदामि वा? आम् महोदय. प्रथमचित्रे मन्दिरं वाराणस्यां काशी विश्वनाथ मन्दिरम् इव दृश्यते. भवत्याः चिन्तनं सम्यक् एव. समीचीनम्. अनुमानं समीचीनमेव. अस्तु. मन्दिरस्य शिखरं सुवर्णपत्रेण आच्छादितम् अस्ति. मन्दिरस्य शिखरं सुवर्णपत्रेण आच्छादितम् अस्ति. मन्दिरस्य वास्तुकला उत्तरभारतीय नागरशैली अस्ति. अन्ये द्वे प्रसिद्धे मन्दिरनिर्माणशैलौ स्तः द्राविडशैली, वेसरशैली च. वेसरशैली नागरद्राविडशैल्योः मिश्रणम् अस्ति. अपि च कलिङ्गशैली अपि वर्तते. तावदेव. धन्योऽस्मि महोदय. महीधन् महोदय. अहम् अन्तिमं चित्रं शृणोमि. सोपानं वा अथवा श्रीकृष्णस्य वा? अत्र पादक्रमणी अस्ति किल? पादक्रमणी. अस्तु अस्तु, सोपानम् अथवा पादक्रमणी. अस्तु. एतत् छायाचित्रं प्रथमवाक्यम् एतत् छायाचित्रं नास्ति, किन्तु रेखाचित्रम् अस्ति. आम्. द्वितीयवाक्यम् एषः चित्रः पादक्रमाणि दर्शयति,
यत्र आरोहणं कर्तुं शक्यते। हम्म। तृतीयवाक्यानि एतत् चित्रं कृष्णश्वेतचित्रम् अस्ति। अस्तु। हा, सोपानमपि वक्तुं शक्यते। अस्तु हम्म, धन्यवादः। अस्तु, तर्हि अग्रे गच्छामः। होलिकायाः दहनम् अथवा काव्यमहोदय भवती एव वदतु, आम्, कस्मिन् विषये भवती वदिष्यति इति। आम् अहं लिखितवती किमपि दोषाः अस्ति चेत् कृपया सीमा सम्यक् महोदय करोतु। अस्ति निवारणार्थम्। आम् आम् अस्तु। नमः सर्वेभ्यः। प्रथमे तु अस्माकं भारतदेशः विविधतास्थानमस्ति। केवलं भाषासु न, केवलं जनेषु न, केवलं आचरणेषु न, अस्मिन् देशे प्रतिपदे, प्रतिकोणे, प्रतिमार्गे अपि वयं विविधतां द्रष्टुं शक्नुमः। अस्मिन् देशे वयं बहूनि उत्सवानि आचरामः। अतः अहं मन्ये भारतदेशः उत्सवभूमिः इति वदामः चेत् किमपि दोषः न भवति। भारतदेशे प्रत्येकस्य उत्सवस्य स्वकीया कथा भवति, स्वकीयरहस्यं भवति। उत्सवाः केवलं भोगार्थं नाममात्रं, केवलं आनन्दार्थम् आचरामः चेत् तत्र किमपि दोषः नास्ति, किन्तु किमपि ज्ञानं महत्त्वं न प्राप्नुमः। अतः अस्मिन् कथायाम् अद्य वयं फाल्गुणमासस्य शुक्लपक्षस्य पूर्णिमातिथौ उपरि किञ्चित् चर्चा कुर्मः, किञ्चित् जानीमः च। तद्दिनं कः विशेषः? तद्दिनं पूर्णिमा अस्ति, किन्तु किञ्चित् विशेषपूर्णिमातिथिः अस्ति। होली पूर्णिमा, वर्णोत्सवः। अस्मिन् दिने सर्वे वर्णेः क्रीडां कुर्वन्ति। गृहे मधुरखाद्यानि पचित्वा पूजां कृत्वा खादन्ति। रात्रौ अग्निकुण्डं दहन्ति, नर्तनं गानं कुर्वन्ति। किन्तु किमर्थम् अस्य आचरणस्य कथा का इति अद्य वयं जानीमः। होली इति पदं होलिका इति पदात् आगतम् अस्ति। होलिका एका राक्षसी। सा हिरण्याक्षस्य हिरण्यकशिपोः सहोदरी आसीत्। हिरण्यकशिपुः एकः हरिद्वेषी। विष्णुः यदा हिरण्याक्षः भूमिम् अपहरणं कृतवान्, तदा वराहरूपं धारयित्वा तस्य संहारं कृतवान्। हिरण्यकशिपुः हिरण्याक्षस्य सहोदरः। सः घोरं तपः कृत्वा ब्रह्मणः अनुग्रहेण वरं प्राप्तवान्। किन्तु दैवक्रीडां पश्यतु। अप्रियम् अस्माकं दैवस्य प्रियं भवति। What is unpleasant to us is most dearest to our feet. अतः अस्माकं हिरण्यकशिपुः पुत्रः प्रह्लादः इति महाविष्णुभक्तस्य रूपेण जन्म प्राप्तवान्। पिता विष्णुद्वेषी, किन्तु पुत्रः महान् विष्णुभक्तः। एतदेव खलु विधेः क्रीडा। किन्तु उभौ अपि एकं समानं कार्यं कुर्वन्तौ स्तः, हरिजपम्। एकः भक्त्या मनसि जपं कुर्वन् अस्ति, किन्तु अन्यः द्वेषं कृत्वा एव हरिः हरिः इति क्रोधेन चिन्तनं कुर्वन् अस्ति। उभौ अपि जपमेव। सः प्रह्लादस्य भक्तिं सहितुं न शक्तवान्। अतः प्रह्लादस्य हननं कर्तुं बहूनि योजनानि कृतवान्। सर्पमण्डले बालं प्रह्लादम् उपवेशितवान्। पर्वतशिखरात् क्षिप्तवान्, विषमपि पायितवान्। द्वेषः। कति पर्यन्तं मनुष्यस्य मनः कठोरं कर्तुं शक्यते खलु। एकः पिता स्वपुत्रस्य हननम् इच्छति। पुनरेकवारं विधेः क्रीडा। किन्तु भक्तिः द्वेषमपि निष्फलं करोति। अतः यदा यदा हिरण्यकशिपुः प्रह्लादस्य हननार्थं प्रयत्नं कृतवान्, तदा तदा प्रह्लादस्य भक्तिः तं रक्षितवती। अतः
हिरण्यकशिपोः द्वेषः निष्फलम् अभवत्। होलिका हिरण्यकशिपोः सहोदरी, सा अपि वरधारिणी, सा अग्निदहात् अभयप्राप्ता, सा अग्निना न दह्यते। अतः हिरण्यकशिपुः एकस्मिन् फाल्गुणस्य पूर्णिमादिने तस्याः सहायं याचति, प्रह्लादस्य दहनं कर्तुं योजनां करोति। होलिकायाः ऊरुम् उपरि बालं प्रह्लादम् उपवेश्य अग्निकुण्डं निर्माय सजीवं दहति। किन्तु सर्वदा भक्तेः द्वेषस्य च युद्धे कस्य जयः भवति? भक्तेः एव। अतः अस्मिन् कथायाम् अपि होलिकायाः दहनं प्रह्लादस्य रक्षणं भवति। अतः अस्मिन् दिने होलीपर्व अथवा होलीपूर्णिमा इति प्रख्यातम्। सर्वे अस्मिन् दिने अग्निकुण्डं दहन्ति। अत्र केवलम् आनन्दं भोगः नास्ति, आध्यात्मिकं महत्त्वम् अपि अस्ति। होलिकादहनार्थं वयं वृक्षकाष्ठानि उपयोगं कुर्मः। काष्ठानि अस्माकं सञ्चितकर्मणां प्रतीकम्। अग्निः अस्माकं चैतन्यं सूचयति, अर्थात् अस्माकं स्वरूपम् एव। सर्वाणि आहुतयः अस्माकं अधमभावानां प्रतीकानि सन्ति। इत्युक्ते अस्माकं स्वचैतन्येन अस्माकम् अधमभावानां सञ्चितकर्माणां च दहनं कुर्मः। अस्मिन् दिने अस्माकं मनसः होलिकां दहित्वा परिशुद्धभक्तिभावस्य अर्थात् प्रह्लादस्य स्थापनं कुर्मः। अज्ञानं त्यक्त्वा ज्ञानप्रकाशं प्रति गच्छामः। उत्सवस्य आचरणं पूर्वकथाम् आध्यात्मिककारणं ज्ञात्वा आचरामः चेत् इतोपि सुन्दरं दृश्यते। सम्यक् खलु? सुष्ठु महोदय, सुष्ठु। धन्यवादः। Where was this read from? काव्य महोदय संस्कृतं बहु सम्यक् जानाति महोदय। सा एतत् सर्वं अहं न जानामि तत्र दोषः अस्ति वा न वा इति। अहम् एक दृष्टवान् प्रायशः भवती उक्तवती पर्वणाः अहं चिन्तयामि पर्वणः पुल्लिङ्ग इति, अतः पर्वणाः समीचीनं वा सीमा महोदय? आमाम्। पर्वणानि दोषः प्रायशः अहं चिन्तयामि। अपि च कृपया आरम्भात् पूर्वं यथा सर्वान् अभिवादितवती तत् पुनः वदतु। तत् अस्माकं भारतदेशः तत् न अभिवादनं कथं कृतवती उक्तवती? अभिवादनं नमः सर्वेभ्यः इति। नमः सर्वेभ्यः। नमः सर्वेभ्यः सम्यक् वा? नास्ति वा? नमः सर्वेभ्यः इति अहं श्रुतवान्। आमां नमः सर्वेभ्यः। तर्हि नमो वः। नमो एक व्यक्ति एव अस्ति चेत् नमस्ते अथवा नमो नमः। यदि द्वौ अस्ति चेत् नमो वाम्। यदि बहवः जनाः सन्ति चेत् नमो वः। अस्तु, नमो वः अथवा नमः सर्वेभ्यः। अस्तु, धन्यवादः। धन्योऽस्मि। सम्यक् आसीत् काव्य महोदय। भवत्याः लेखन प्रौढता वा अथवा निपुणता दृश्यते, सम्यक् दृश्यते। अग्रे गच्छामः। शब्दस्य उपयोगं कुरु। अद्य शब्दः अस्ति मुष्णाति। एतत् आङ्ग्लभाषायां राकून् इति। रघुवीरस्य कोशस्य अनुसारे भल्लकः, परन्तु भल्लकः कैन् बी एनी बेर्। अर्थात् प्रायशः we don't have an appropriate term, परन्तु they are known for चौर्यं. So मुष्णाति इत्युक्ते typically it's used for
taking something away. So उदाहरणार्थं रात्रौ चोरः ग्रामात् धनं मुष्णाति. सः क्रोधं मुष्णाति. अत्र it's being used in a way for controlling anger. सः क्रोधं मुष्णाति. सः सुखं मुष्णाति. He takes away happiness. अत्र सः दुःखं ददाति. अतः सः सुखं मुष्णाति. अस्तु, सर्वे एकमेकं कृत्वा प्रयासं कुर्वन्तु. अवगतं खलु किं करणीयमिति? आमाम्. Jagannath Moday, you are able to follow what needs to be done? So we have to create sentence with the word mushnati, which means to steal or take away. Yes. Okay. I Astu. could, and that picture, like you say, was raccoon. Mm-hmm. But it's about the word mushnati. So I could say sentence, Bhagavan vayam hridayam mushnati. पुनः Bhagavan hridayaha mushnati. Oh, okay. मम इष्टदेवता मम हृदयम् एव मुष्णाति वा? My इष्टदेवता is taken in my heart. अस्तु. महीन्दन् महोदय. सूर्यः शीतलं मुष्णाति. ओ. सुष्टु. धन्यवाद. What was the word the sun steals? पुनः महोदय. सूर्यः इत्युक्ते. Oh no, you want the vakyam किमिति वा? So the sun steals. I don't understand the word. Shitalam. Okay, Surya. Yeah, Shitalam is coldness. Oh, okay. Shitalam. He takes away the coldness. Mm-hmm. यदि यदि चोरः मुष्णाति तर्हि आरक्षकः निगृह्णाति. श्रीकृष्णः नवनीतं मुष्णाति. अत्र चोरयति मुष्णाति द्वयोर्मध्ये एम्फसिस् भेदः अस्ति वा? कथं महोदय? Between the words mushnati and chorayati, is there a nuance difference of emphasis? Like chorayati can be like, can be a little innocent, but mushnati is a much more grave kind of a thing. Is it so? तदहं न जानामि. We'll have to see Panini, the root of mushna, no? And chor churva chora dhatu Chura dhatu and mush dhatu. Mush dhatu. अर्थ व्यत्यास भवत्याः प्रश्नः सम्यक् एव. अहम् अन्वेषणं कृत्वा वदामि महोदय. अस्तु. काव्य महोदय. ब्रिटन् जनाः भारतदेशस्य तथा अन्य बहूनि देशानां धनं मुष्णितवन्तः.
अग्रे सरामः। हा, अधुना अहं सुलभ नियमाः स्थापनं कर्तुम् इच्छामि। यदा अग्रे किं भविष्यति क्रीडा वयं क्रीडामः, तत्र पूर्वतया कथं वक्तव्यम्, अस्तु। परन्तु कथामालिन्यां किं करणीयम् इत्युक्ते एकं वा अथवा द्वे वाक्ये उक्त्वा तदनन्तरम् अन्य कोऽपि तस्मात् अग्रे नेतुं प्रयासं करणीयम्। अवगतं खलु? द डिफरेन्स् बिट्वीन्, व्यत्यासः किम् इति? अग्रे किं भविष्यति, कथामालिनी। Okay. जगन्नाथ महोदय, अवगमनम् अस्ति वा? So we have to create some गतवासरे sentences. अग्रे किं भविष्यति आसीत् खलु? तत्र किं वयं अकर्वं? पूर्वतया कथा उक्तवन्तः खलु? तदनन्तरं प्रथमं भवान् पूर्वतया कथा उक्तवान्, तदनन्तरं काव्यमहोदय पूर्वतया उक्तवती, अन्य कथा वयं सर्वे प्रयासं कृतवन्तः। परन्तु कथामालिन्यां वयं सर्वे मालयकारः इति स्वीकरोमि। अर्थात् we are all contributors to the story. It's not an independent story that we are trying. अवगतं वा? Okay, each of us maybe a sentence. Yes, either sentence or 2-3 sentences also if required. It's up to you. But we continue the same story. So I'm creating a distinction between the Agre Kim Bhavishyati activities that we have and Katha Malini. So this will be the difference. Okay. So Kimbho Katha Malekaraha Adho Likita Shabdanam Prayogam Kritva Paryayena Katham Kathayamaha. Paryayena ityukte in turns, turn wise. Paryayena Katham Kathayamaha. Now, so these are some terms. Try to use at least one of these terms before you finish your turn. Yada bhavati अथवा भवान् वाक्यानि रचयितुं प्रयासं करोति, एकशब्दं at least इत्युक्ते किम्? अहं दृष्ट्वा वदामि. At least use one of these terms. Patni Sundaram Mridangam Shrinoti. Shrunoti. Astu. Shrinoti. And the Bharya playing. Vadayati. Vadyam vadayati va? So my word was. So you're starting the story saying Patihi. Punaha Mode? What is your vakya? Yeah, Pati means husband, I guess. You wanted to say Patni va? Okay. Sundaram Mridangam Shrinoti. Okay, so she's not playing, she's hearing, you're saying. She's hearing good mridangam, is it? Astu. So I was actually meaning the husband, Pati maybe, or how do you say? Patihi. Patihi. Tasya bharyayaha mridangavadyam shrunoti. Astu. So that is your first sentence. Okay. So that's the start of our story.
मार्गे अन्यजनाः अपि वाद्यगीतं शृण्वन्ति। केचन जनाः केचन जनाः तिष्ठन्ति, केचन जनाः उपविष्टः सन्ति। ओके, I added more context. अग्रे केचन जनाः बहु क्रुद्धाः भवन्ति, ओ अन्ये नृत्यं करोति सङ्गीतं श्रुत्वा। केचन जनाः दूरवाण्यां भावचित्रं गृह्णन्ति। अवाहरन्ति वा? वाहरन्ति, download is different, no? अस्तु. You want to say they're uploading it, va? What is happening? They are taking photographs. Oh, अस्तु अस्तु अस्तु. अस्तु, अहं क्रमेण पर्यायेण कुर्मः। अतः अहं संख्या ददामि। जगन्नाथ महोदय प्रथमं, द्वितीयं मम संख्या, तृतीय सीमा महोदय, चतुर्थ महीन्दन् महोदय, पञ्चम काव्य महोदय। अग्रे महीन्दन् महोदय भवान् वदतु। अत्र व्यक्ति पदवी सङ्गीतम् उत्तमम् इति। अस्तु। पतिः अपि मृदङ्गं वादितुं भिक्षते वा? सम्यक् अस्ति वा? भिक्षते। जगन्नाथ महोदय, अग्रे भवान् एव। Pati Baryo cha tishtati. अस्तु, ओके। पति भार, so you can say pati patnyau, that way. Bharya, I think, is akaranta, so it will become pati bharye when you do the samas. So you can say pati patnyau tishtatah. Tishtatam va? Tishtata. That's a double count. Tishtatam. They are standing. पठति पठतः पठन्ति, पठसि पठतः पठतः, पठामि पठाव पठामः। भवान् कस्मिन् लकारः उपयोगं कर्तुम् इच्छति? So the proper form would be tishtataha, not tishtanti, not tishtati, tishtataha. न अवगतं महोदय, कथं? I'm just saying one simple sentence. They are standing both. So you're saying the vakyam is pati patnyau tishtatham va? Tishtataha. तिष्ठतः इति वदन् अस्ति जगन्नाथ महोदयः। Tishtataha. तिष्ठतः सम्यक् अस्ति। यदि तिष्ठतां वक्तुम् इच्छति चेत् अहम् अस्तु। अग्रे सीमा महोदय। Tishtata Jagannatha Vadati.
किं वदामि Hmm. वर्णचूर्णं जैविक अस्ति इति मन्ये। वर्णचूर्णं जैविक अस्ति इति मन्ये। जैविक इत्युक्ते किं महोदय? Organic. Oh. The color powder Mhm. is organic, I assume. अस्तु. I think. नास्ति नास्ति चेत् आरोग्यार्थं बहु सम्यक् नास्ति खलु। अस्तु अस्तु. सङ्गीतं वाद्यं श्रुत्वा जनसङ्ख्या वर्धयति, अतः केचन जनाः अग्रे तिष्ठन् जनान् अतिप्रनुद्य कोलाहलं कुर्वन्ति। अवगतं वा? न अवगतं महोदय, अनुवादं करोतु। So I am saying, hearing the music, the Janasankhya went up. Some people started pushing the people in front of them. Upavishtan, sorry, not Upavishtan. I said Tishtan. What did I say? I forgot. Vismritaman. Or I think I said Upavishtan. Whatever it is, they are pushing the people. And kolakhala means noise. You Yes, they are also making said. ruckus. Yeah. पतिः दूरतः गोस्य उद्घोषं शृणोति। पतिः दूरतः उद्घोषं शृणोति वा? गोस्य, cow is calling. गोस्य Oh, उद्घोषं okay. Cow. शृणोति। Okay. You want to say the cow. Okay. Yeah. But what is the root word, Mahoday? Goshya. गो इत्युक्ते cow किल? गोस्य, I mean, I'm not sure it's vibhakti is correct. The cows, I want to say cows. अस्तु अस्तु. Cow sound. Yeah, cows अहं calling. दृष्ट्वा वदामि. गौः गावौ गावः, गां गावौ गाः, गवा गोभ्यां गोभिः, गवे गोभ्यां गोभ्यः, गोः गोभ्यां गोभ्यः, गोः गवोः गवां, गवी गवोः गौषु. पुनः वदतु महोदय, भवान् किं वक्तुम् इच्छति? I want to say like Patihi Durataha in the far distance, hearing the call of the cow. Now, if you want So it to should hear be the Shashti cow, Vibhakti, right? Goho. Shashti, yeah. हाँ, Yes. गोहो. हाँ, गोहो. हाँ. Patihi goho. Is it one cow or multiple? One. Multiple va? Tarhi goho na gavam. Gavam. Patihi Durataha Gavam Udgosham Shrunoti. अस्तु. काव्य महोदय. मार्गे वीते एकः बालकः एकं पुष्पम् अवचित्वा महिला प्रति ददाति. अवचिनोति भवती कथम् उपयोगं कृतवती? अवचित्वा इति. अवचित्वा समीचीनं वा इति अहं चिन्तयामि. एकनिमिषम्. अत्र अवचिन्त्य प्रायशः भविष्यति. किमर्थम् इत्युक्ते ल्यप् प्रत्यये यदि उपसर्ग अस्ति चेत् तदा उपयोगः करणीयम्. आमाम्.
अवचिन्य वा किमस्ति? अवचिन्य अहमपि चिन्तयामि एकनिमिषम् सीमा महोदय भवती जानाति किम् पुनः पृच्छतु। ल्यप् प्रत्यय अवचिनोति उपयोगं कथम् अवचिनोति वा? अवचिनोति परन्तु ल्यप् प्रत्यय एज इन हैविंग प्लग्ड अर्थम में अवचिनोति अवचिनोति वा? हाँ परंतु ल्यप् प्रत्यय काव्य महोदय ची धातु अस्ति अतः चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुतः चिन्नुथ चिनोमि चिन्नुवः चिन्मः अत्र अवचिनोति इज टू प्लग परंतु यू वांट टू से हैविंग प्लग्ड खलु आम् कृदन्ते चयनम ओहो हो ल्युट् ल्युट् चायकः ल्यप् चयनं करोति इति उपयोगं कर्तुं शक्नोति वा? You want to say it should be chosen, right? No, having chosen is how she used it. काव्य महोदय चयनं कृत्वा इति उपयोगं करोतु। अस्तु गीते एकः बालकः चयनं कृत्वा अवचयनं कृत्वा वा हाँ अवचयनम् आम् सम्यक् सम्यक् अवचयनं कृत्वा अवचयनं एकं पुष्पम् अवचयनं कृत्वा महिलां प्रति ददाति। ओ चित्वा is the option. चित्वा चित्वा अवचित्वा वा तर्हि परन्तु अवचित्वा सम्यक् नास्ति इति अहं चिन्तयामि बिकास् when you have the हाँ चित्वा अस्तु जगन्नाथ महोदय पाति चिन्तयाति आद्य होली महोत्सव अस्ति आवाम् उपविष्टु उपविशामि अहम् उपविशामि इति वा? We should sit down. Oh, okay. We should sit down. Arthat, you want to use vidhiling. No, not vidhiling. Upavishtu. Vidhiling eva. So you want to say tishtha, but with Upavishtu. It's kind of like gacha too. No, एकनिमिषम् अहं वदामि महोदय
you want to say tishta, but you want to use, so the dhatu is tha, and you want to use vidhiling, right? We should sit. Yes, yes. So ek nimisham. So it would be Vayam tishtaniyam. that if you use the pratyay. But I think if you want to use vidhiling, you can say tishte, tishtetham, tishteyuhu, tishtehe, tishtetam, tishteta, tishteyam, tishteva, tishtema. So you want to say I should sit? Is he the only one sitting, or are both of them going to sit? Both of us. Tishteva. Tishteva. Yes, tishteva. But what Seema Moday said is also applicable. You can use the aniyar pratyay. पुनः एकवारं वदतु महोदय वाक्यं. मम वाक्यं. पति चिन्तयति अद्य होली महोत्सवम् अस्ति, आवां तिष्ठेव. उपविष्टेव. अस्तु. एतत् अन्तिमवर्तुलम् अस्ति, अतः सीमा महोदय. I think you would just say the couple thought of sitting down a little better. Dampati. Okay. So dampati. Instead of pati patni and because we are not very perfect in Sanskrit, it will be easier to make declensions with couple. Astu Mohoday, you can re-say the sentence. What was this English sentence he wanted to say? He wants to say, because it's Holi Mahotsav, we should sit down. We should both sit down. Holi Parvanartham Avam Tishtaniyam. Astu, okay. Adhuna bhavatyaha vakyam vadatu. What can I say? उत्तर भारते बहु सम्यक्तया होली पर्वणं अनुसरणं भवति. नोट् अनुसरणम्, आचरणं भवति. अस्तु. महीन्दन् महोदय गावः उपरि उक्तवान्, परन्तु तदनन्तरं किम् अभवत् तस्मिन् विषये? गोः पुनः आह्वयति. घोषणं करोति. अतः तत् श्रुत्वा कृषकः चिन्तयति, ओ गोदोहनं समयं आरम्भं गोदोहनम् अभवत्, गोदोहनं समयम् अभवत्, अधुना एव आरम्भं करणीयम् इति श्रुत्वा सः गच्छति. अहम् उक्तवान्. दृढम् अवचिन्त्वा गच्छति. दृढम् अवचिन्त्वा गच्छति. किं महोदय? दृढं ग्रास्. He plucked the grass. ओके. तृणम्. अस्तु. तृणं गच्छति. सः तृणं तावत् पर्यन्तं सः तृणम् अवचिनोति, परन्तु तदनन्तरं सः अत्र गच्छति. अस्तु, गच्छति. अस्तु, ओके. काव्य महोदय, अन्तिम वा वाक्यम्? आम्. पतिः गोदोहनं कर्तुं गच्छति, किन्तु पत्नी तत्र एव उपविश्य तस्याः दूरवाणी एकं चलनचित्रम् अवाहरत्. न अत्र पुनः अव अस्ति, अतः
हरित्य कथं गच्छति इति अहं न जानामि। अवाहरत्य वा हरित्य वा? अवाहरति हा अनन्तरं तत् द्रष्टुं प्रारम्भं करोति। ये अस्तु। अन्तिम अत्र एव स्थापयामः, परन्तु समय अस्ति चेत् यदि भवन्तः इच्छन्ति चेत् चन्दामामा अधुना आरम्भं कर्तुं शक्नुमः। किं कुर्मः? मया गन्तव्यम्। अस्तु। अग्रिमशनिवासरे अहं न भविष्यामि, परन्तु चन्दामामा कथा पुनरक्षणीयः खलु? पुनरीक्षणीय इति अहं चिन्तयामि। अतः अग्रिमशनिवासरे पुनर्मिलामः। शुभरात्रि। शुभरात्रि। शुभरात्रिः। राम राम। पुनर्मिलामः।